तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव। तस्मिन् कार्ये निर्योगी
प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा
हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय
दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव।
तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी
प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव तस्मिन् कार्ये निर्योगी प्रमणं हरिसत्तमा हनुमान् यत्नमस्ताय दुःखं क्षयकरो भव।